श्रीगुरुभ्यो नमः। हरिः ओम्। अथ पञ्चामृतस्नानमन्त्राः। अथ क्षीरस्नानम्। ॐ आप्याजस्व समेतु ते विश्वतः सोमवृष्णिजम् भवावाजस्य सङ्गथे। क्षीरस्नानं समर्पयामि शुद्धोदकेन स्नपयिष्ये। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व माम् भवोद्भवाय नमः। शुद्धोदकस्नानं समर्पयामि। अथ दधिस्नानम्। ॐ दधिक्राव्णो अकालिशन् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयुगुंसितारिषत्। दधिस्नानं समर्पयामि। अथ शुद्धोदकस्नानम्। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। शुद्धोदकस्नानं समर्पयामि। अथ आद्यस्नानम्। ॐ शुक्रमसि ज्योतिरसि तेजोऽसि देवो वः सवितोत्पुनात्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः। आद्यस्नानं समर्पयामि। अथ शुद्धोदकस्नानम्। ॐ अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। शुद्धोदकस्नानं समर्पयामि। अथ मधुस्नानम्। ॐ मधुवातारतायते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्त्वोषधीः मधुनक्तमुतोषसि मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। मधुस्नानं समर्पयामि। अथ शुद्धोदकस्नानम्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। शुद्धोदकस्नानं समर्पयामि। अथ शर्करास्नानम्। ॐ स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादर्मित्राय वरुणाय वाजवे बृहस्पतये मधुमाङ्गदाभ्यः। शर्करास्नानं समर्पयामि। अथ शुद्धोदकस्नानम्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। शुद्धोदकस्नानं समर्पयामि। अथ फलस्नानम्। ॐ या फलिनीर्जा अफला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः। अथ गन्धोदकस्नानम्। गन्धद्वारान्दुराधर्षान् नित्यपुष्टान्